ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ। आरोहत जनित्रीं जातवेदसः पितृयाणैः संवा आरोहयामि। अवाढव्येषितो हव्यवाह एजानं युक्ताः सुकृता आन्धत्तलोके देवा यज्ञमृतवः कल्पयन्ति हविः पुरोडाशं सृचो यज्ञायुधानि तेभिर्याहि पतिभिर्देवयानैर्यैरेजानाः स्वर्गं यन्ते लोकम् ऋतस्यापन्थामनुपश्य साध्वङ्गीरसः सुकृतो ये नायन्ते तेभिर्याहि पतिभिः स्वर्गं यत्रा आदित्या मधु भक्षयन्ति तृतीये नाके अधिविश्रयस्व त्रयः सुपर्णा उपरस्य मायो नाकस्य पृष्ठे अधिविष्टपेश्रिताः स्वर्गालोका अमृतेन विष्ठा इषमूर्जं यजमानाय दुह्राम्। जुहूर्दा आधारद्यामुपभृदन्तरिक्षं ध्रुवादा आधारपृथिवीं प्रतिष्ठां प्रतिमान् लोकाघृतपृष्ठाः स्वर्गाः कामं कामं यजमानाय दुह्राम्। ध्रुवा आरोह पृथिवीं विश्वभो ओजसमन्तरिक्षमुपभृदाक्रमस्व जुहोद्याङ्गच्छ यजमानेन साकं स्रुवेण वत्सेन दिशः प्रपेनाः सर्वा धुक्ष्वा हृणीयमानः। तीर्थैस्तरन्ति प्रवतो महीरिते यज्ञाकृतः सुकृतो ये नायन्ते अत्रा आदधुर्यजमानाय लोकं दिशो भूतानि यदकल्पयन्ता। अङ्गिरसमयनं पूर्वो अङ्गिरा आदित्यानामयनं गार्हपत्यो दक्षिणानामयनं दक्षिणाग्निः महिमानमग्नेर्विहितस्य ब्रह्मणा समङ्गः सर्वा उपायाहि शग्मः। पूर्वो अग्निष्ट्वा आतपतोषं पुरस्ताच्छं पश्चात्तपतो गार्हपत्यः दक्षिणाग्निष्टे एतपतो शर्मा वर्मोत्तरतो मध्यतो अन्तरिक्षाद्दिशो देशो अग्ने परिपाहि घोरात्। यूयमग्ने शन्तमाभिस्तनूभिरेजानमभिलोकं स्वर्गम् अश्वा भूत्वा पृष्टिवाहो वहाथ यत्र देवैः सधमादं मदन्ते। शमग्ने पश्चात्तपाशं पुरस्ताच्छमुत्तराच्छमाधरात्तापैनम् एकस्त्रेधा विहितो जातवेदः सम्यगे एनन्देहि सुकृता आमुलोके। शमग्नयः समिद्धा आरभन्तां प्राजापत्यं मेध्यं जातवेदसः श्रुतं कृण्वन्त इह मावाचिक्षिपन्न यज्ञ एते विततः कल्पमान एजानमभिलोकं स्वर्गं तमग्नयः सर्वाहुतं जुषन्तां प्राजापत्यं मेध्यं जातवेदसः श्रुतं कृण्वन्त इह मावाचिक्षिपन्न। ईजानश्चितमारुक्षदग्निन्नाकस्य पृष्ठाद्दिवमुत्पतिष्यन् तस्मै प्रभातेन भासो ज्योतिषेमान् स्वर्गः पन्थाः सुकृते देवयानाः। अग्निर्होता अध्वर्युष्टे बृहस्पतिरिन्द्रो ब्रह्मा दक्षिणातस्ते अस्तु। हुतोऽयं संस्थितो यज्ञ एते यत्र पूर्वमयनं हुतानाम्। अपूपवान् क्षीरवांश्चरुरेहसे एदतो। लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवान्दधेवांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवान्द्रप्सवांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवान् घृतवांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवान् मांसवांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवानन्नावांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवान्मधुमांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवान् रसवांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपवानपवांश्चरुरेहसे एदतो लोककृतः पथीकृतो यजामहे ये देवानां हुतभागा इह स्था। अपूपापेहितान् कुम्भान्यांस्ते देवा अधारयन् ते ते सन्तु स्वधावन्तो मधुमन्तो घृतश्च्युताः। यास्ते धाना अनुकिरामि तिलमिश्रा स्वधावतेः तास्ते सन्तोद्भिः प्रभ्विस्तास्ते यमो राजानो मन्यताम् अक्षेतिं भूयसीम्। द्रप्सश्च स्कन्दपृथिवी मनोद्यामीमञ्च योनिमनो यश्च पूर्वाः समानं योनिमनो सञ्चरन्तं द्रप्सञ्जुहोम्यनो सप्तहोत्रा आह। शतधा आरं वायुमर्कं स्वर्विदं नृचक्षसस्ते अभिचक्षते रयिम्। ये पृणन्ति प्रचायच्छन्ति सर्वदा ते दुह्रते दक्षिणां सप्तमातरं। कोशं दुहन्ति कलशं चतुर्बिलमिडां धेनुं मधुमतीं स्वस्तये। ऊर्जं मदन्ते मदेतिं जनेष्वग्ने माहिंसेः परमेव्यो ओमन्। एतत्ते देवः स वेतावासो ददाते भर्तवे। तत्त्वं यमस्य राज्ये वसा आनस्तार्प्यञ्चरा। धानाधेनुरभद्वत्सो अस्यास्तिलो अभवत्। तां वै यमस्य राज्ये अक्षेतामुपजीवते। एतास्ते असौ धेनवः कामदुघा भवन्तो। ये नेष्येनेः सरोपाविरोपास्तिलवत्सा उपातिष्ठन्तो त्वात्रा। येनेर्धाना हरिणेष्येनेरस्य कृष्णाधानारोहिणीर्धेनवस्ते। तिलवत्सा ऊर्जमस्मै दुहाना विश्वाः आसन्त्वनपस्फुरन्तेः। वैश्वानरे हविरिदञ्जुहोमि साहस्रं शतधा आरामुत्सं। स बिभर्ति पितरं पितामहान् प्रपितामहान् बिभर्ति पिन्वमानः। सहस्राधारं शतधा आरामुत्समक्षेतं व्यच्यमानं सलीलस्य पृष्ठे। ऊर्जन्दुहानमनपस्फुरन्तामुपासते पितरस्वधाभिः। इदं कसा आम्भोचयनेन चितं तत्स जाता अवापश्यतेता मर्त्यो यमामृतत्वमेति तस्मै गृहान् कृणुत यावत्स बन्धु इहैवैधे धनासनेरिह चित्त इह क्रतुः इहैधे वीर्यावत्तरो वयोधा अपराहतः पुत्रं पौत्रमभितर्पयन्तेरापो मधुमतेरिमाः स्वधां पितृभ्यो अमृतं दुहाना आपो देवीरुभयांस्तर्पयन्तो आपो अग्निं प्रहेणुत पितॄन् यज्ञं पितरो मे जुषन्ताम् आसेनामूर्जमुपाये सचन्ते तेनो रयिं सर्वावेरन्नियच्छान समिन्धते अमर्त्यं हव्यावाहं घृतप्रियं सवेदानिहितान् निधीन् पितॄन् परावतो गतान् यन्ते मन्थं यमो ओदनं यन्मांसं निपृणामि ते ते सन्तु स्वधावन्तो मधुमन्तो घृतश्च्युताः यास्ते धाना अनुकिरामि तिलमिश्रा स्वधावतेः तास्ते सन्तोद्भिः प्रभ्विस्तास्ते यमो राजानो मन्यताम् इदं पूर्वमपरं नियानं येन ते पूर्वे पितरः परे एताः पुरोगवाये अभीषाचो अस्याते त्वा आवहन्ति सुकृता आमुलोकं सरस्वतीं देवयन्तो हवन्ते सरस्वते मध्वरेतायमाने सरस्वतीं सुकृतो हवन्ते सरस्वते दाशुषे वार्यन्दात सरस्वतीं पितरो हवन्ते दक्षिणा यज्ञमाभिनक्षमाणाः आसद्यास्मिन् बर्हिषे मादयध्वमनमेव इषा आधेह्यस्मे सरस्वती या सरथं ययाथोक्थैः स्वदाभिर्देवि पितृभिर्मदन्ते सहस्रार्घमिडा अत्र भागं राजस्पोषं यजमानाय धेहि पृथिवीं त्वा पृथिव्यामावेशयामि देवो नो धाता प्रतेरात्यायोः परापरैतावसो विद्वो अस्त्वधा अमृताः पितृषु सम्भवन्तो आप्रत्यावेथामपातान् व्रजेथां यद्वा आमभेभा अत्रोचुः अस्मादेतामग्न्यौ तद्वशे एयो धातुः पितृष्विह भोजनौ मम ये यमागन्धक्षेणा भद्रतो नो अनेन दत्ता सुदुघा अवयोधाः यौवने जीवानोपपृञ्चते जरा पितृभ्या उपासंपराणयादिमान इदं पितृभ्यः प्रभरामि बर्हिर्जीवन् देवेभ्य उत्तरं स्तृणामि तदारोह पुरुषा मेध्यो भवन् प्रते त्वा जानन्तु पितरः परे एतम् एदं बर्हिरसदो मेध्यो भूः प्रति त्वा जानन्तु पितरः परे एतम् यथा परुतन्वा आं संभरस्वागात्राणि ते ब्रह्मणा कल्पयामि पर्णो राजा आपिधानं चरोणामूर्जो बलं सह ओजो न आगन्न आयुर्जीवेभ्यो विदधद्दीर्घायुत्वाय शतशारदाय ऊर्जो भागो य इमं जजानाश्मान्ना आनामाधिपत्यं जगाम तमर्चत विश्वमित्राहविर्भिः स नो यमः प्रातरं जीवसे एधात् यथा यमाया हर्म्यमवापन् पञ्चमानवाः एवावापामि हर्म्यं यथा मे भूरयोसता। इदं हिरण्यं बिभृहि यत्ते पिता बेभः पुरा स्वर्गं यतः पितुर्हस्तं निर्मृढ्ढे दक्षिणम्। ये च देवा ये च मृता ये जाता ये च यज्ञियाः तेभ्यो घृतस्य कुल्यै एतो मतोदाराव्युन्दते वृषा आमतेनां पवते विचक्षणः सूरो अह्नां प्रतरे एतोषसां दिवः प्राणस्सिन्धूनां कलशान् अचिक्रददिन्द्रस्य हार्दे मा वेशन्मानेशया वेशस्ते धूम ऊर्णोतु दिविशं शुक्र आततः सूरो न हि द्युता त्वं कृपापावकरोचसे। प्रवा एतेन्दुरिन्द्रस्य निष्कृतिं सखा सख्युर्न प्रमीनाति सङ्गीरः मर्य इव योषाः समर्शसे सोमः कलशे एषतया अमनापथा अक्षन्नमीमदन्ता ह्यव प्रियान् अधूषता अस्तोषता स्वभानवो विप्रायविष्ठा एमहे आया आतपितरः सोम्यासो गम्भीरैः पतिभिः पितृयाणैः आयोरस्मभ्यं दधतः प्रजां च रायश्च पोषैरभिनः सचध्वम् परा आयातपितरः सोम्यासो गम्भीरैः पतिभिः पूर्याणैः अधा आमासि पुनराया आतनो गृहान् हविरत्तुं सुप्रजसः सुवीराः यद्वो अग्निरजहादेकमङ्गं पितृलोकं गमयं जातवेदाः तद्वा एतत्पुनराप्या आययामि साङ्गाः स्वर्गे पितरो मादयध्वम् अभूद्दूतः प्रहेतो जातवेदाः सायन्यह्ना उपावन्द्यो नृभिः प्रादाः पितृभ्यः स्वधया ते अक्षन्नद्धि एव प्रजाता हवेंषे। असौ हा इह ते मनः ककुत्सलमिव जामयाः अभ्ये एनं भूम ऊर्णुहि शुम्भन्तान् लोकाः पितृषदनाः पितृषदने त्वा लोक आसादयामि येऽस्माकं पितरस्तेषां बर्हिरसे उदुत्तमं वरुणापाशमस्मदवाधमं विमध्यमं श्रथाय अधा वयमा आदित्यव्रते तवाना आगसो अदेतये स्याम प्रास्मत्पाशान्वरुणमुञ्चा सर्वान्यैः स मामे बध्यते यैर्व्यामे अधा आजेवेम शरदं शताने त्वया आराजन्गुपेता रक्षामाणाः अग्नये कव्यावाहनाय स्वधा नमः सोमाय पितृमते स्वधा नमः पितृभ्यः सोमावद्भ्यः स्वधा नमः यमाय पितृमते स्वधा नमः एतत्ते प्रततामः स्वधा ये च त्वामनो एतत्ते एततामः स्वधा ये च त्वामनो एतत्ते एततः स्वधा। स्वधा पितृभ्यः पृथिवेशद्भ्यः स्वधा पितृभ्यो अन्तरिक्षसद्भ्यः स्वधा पितृभ्यो दिवेशद्भ्यः नमो वः पितर ऊर्जे नमो वः पितरो रसाय नमो वः पितरो भामाय नमो वः पितरो मन्यवे नमो वः पितरो यद्घोरं तस्मै नमो वः पितरो यत्क्रूरं तस्मै नमो वः पितरो यच्छेवं तस्मै नमो वः पितरो यत्स्योनं तस्मै नमो वः पितरः स्वधा वः पितरः येऽत्र पितरः पितरो येऽत्र यूयं स्था युष्मांस्तेनो यूयं तेषां श्रेष्ठा भूयास्था य इह पितरो जीवा इह वयं स्माः। अस्मांस्तेनो वयं तेषां श्रेष्ठा आभूयास्मा। आत्वा आग्न इधीमहि द्युमन्तं देवाजरं यद्घासा ते पनीयसे समिद्देदयतेद्यवे इषं स्तोतृभ्या आभारा चन्द्रमा अप्स्वा आन्तरासोपर्णोधा आवते दिवे नवो हिरण्यनेमयः पदं विन्दन्ति विद्युतो वित्तं मे अस्य रोदसे। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।